शाय नमः देवा ऊचुः नतास्म स्मविष्णु जगदाधिभूतं सुरा सुरेन्द्रौ जगतां प्रपालकम् यन्नाभिपद्मात् किल पद्मयोनिर्बभूवतम् वै शरणं गता स्मः नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मेच्छातकाया च कलन्ना नम पुनः क्रोडवपूर्धराय जगद्धिताथं युगे युगे भवाय निषूदितोऽयं ह्यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भ यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार सवै त्वया देव हितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयम् नेष्यसि न्तकाले अतो भवानेव च विश्वकारण न ते परम् जीवमजीवमीश यत्किञ्च भूतै च भविष्यरूपम् तथैव रूपम् सर्वम् त्वमेवासिचराचराख्यन् न भाति विश्वं त्वद्रुते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठम् त्वय्येव भातौ सतसत्स्वरूपम् ततो भवन्तं कतमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणै जनन्तेनागता स्म शरणौ शरण्यम् व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रितिवौकसः तुष्टोऽस्मि देवा भद्रम् वो युष्मत्स्तोत्रेण साम्प्रतम् यैदम् पठेद भक्त्या विजय स्तोत्रमादरात् नतस्य दुर्लभं त्रिश देवा त्रिशु लोकेषु कीचन गवांशत सहस्रस्य सम्यक् दत्तस्य यत्फलम् ततफलौ समव आपनोति कीर्तना श्रमणां नरः सर्वकाम प्रदन् देवदेवस्य कीर्तनं अतः परम महाज्ञानं नभूतं न भविष्यति इति पद्मपुराणोक्तं विष्णु विजय स्तोत्रं संपूर्णम्